उपसर्गपूर्वकं रूपं कथं भवति इति पुनरेकवारं पश्यतु। गच्छति इति लट्लकाररूपम् अस्ति चेत् अस्य लङ्लकाररूपं भवति अगच्छत्। लङ्लकाररूपस्य रूपस्य वैशिष्ट्यं किम्? अत्र अकारः अस्ति। सर्वदा लङ्लकाररूपेषु अकारः आगच्छति आदौ। अगच्छत्, अचलत्, अखादत् इति अकारः पूर्वं भवति। अगच्छत्। इदानीं लट्लकारस्य रूपम् उपसर्गसहितं भवति चेत् यथा अनुगच्छति इति अस्ति, तत्र अस्य लङ्लकाररूपं कथं भवति? अनु प्लस गच्छति इत्यस्य लङ्लकाररूपं किम् इति तत्र स्थापनीयम्। अगच्छत्। वस्तुतः किम् अत्र प्रक्रिया का अस्ति? उपसर्गं पृथक्कृत्य इत्युक्ते किम्? उपसर्गं पृथक्कृत्य, पृथक् इत्युक्ते किम्? दूरं स्थापयतु। उपसर्गं दूरे स्थापयतु अनु इति आदौ। अनन्तरं गच्छति। गच्छति इत्यस्य मूलरूपस्य लङ्लकाररूपं किं भवति? तत्रैव अगच्छत् भवति। तदनन्तरं पुनः उपसर्गं योजयतु तत्र। अनु प्लस् अगच्छत्। इदानीम् उ प्लस् अन्वगच्छत्। तथैव सर्वत्र यत्र उपसर्गः भवति एषा एव प्रक्रिया। सर्वत्र यत्र उपसर्गः अस्ति, यत्र विरमन्ति तत्रापि तथैव। विरमन्ति, अत्रापि वि इति उपसर्गः, रमन्ति इति मूलपदमस्ति। रमन्ति इत्यस्य लङ्लकाररूपं किम् भवति? अरमन्। परस्मैपदमिति कारणात् अरमन् इति भवति। इदानीं पुनः वि इति योजयतु। वि प्लस् अ। इकाराकारयोः मेलनेन किं भवति? इकाराकारयोः मेलनेन वेरमन्। वेरमन् इत्येव सर्वत्र चिन्तनीयं। सर्वत्र एषा एव प्रक्रिया भवति। तत् यथा प्रतिष्ठते, तत्र किं भवति? प्रातिष्ठत इति भवति। कथम् अभवत्? प्रातिष्ठते इति प्रतिष्ठते। प्र इति उपसर्गः, पुनः अत्र तिष्ठते इति लट्लकाररूपं भवति चेत् तस्य लङ्लकाररूपं भवति अतिष्ठत। तथा अमोदत इति अस्ति। अमोदत इति तथा अतिष्ठत भवति। प्र प्लस् अ इत्यनयोः मेलनेन प्रा इति भवति। प्रातिष्ठत। अत्र विराजेथे, तत्रापि तथैव अस्ति। विराजेथे, वि प्लस् राजेथे। राजेथे अत्यस्य इति मूलरूपस्य लङ्लकार रूपं भवति अराजेथाम्। सो वि प्लस् अराजेथाम् विराजेथाम्। विजयते, अत्रापि अविजयते इति न भवति। अविजयते नास्ति,
किमर्थं तत्र वि इति उपसर्गः, जयते इति रूपम्, अजयत इति लङ्लकारं, लङ्लकारे रूपं, वि प्लस् अजयत इति व्यजयत इति भवति लङ्लकारे। परन्तु लोट् लकारे अकारः नास्ति, अत्र अकारस्य प्रसक्तिः नास्ति। विजयतां विजयेत अत्र लिङ्लकारे अपि विधिलिङ् इति सम्यक् अस्ति अत्र। महोदय, I have a question. In Prakashante, Vidhilim, we are saying Prakasheran. So this, the end is a na and not na. So it is preceded by ra. So shouldn't it be Prakasheran? न, समीचीनः प्रश्नः। अत्र रेफः वर्तते, प्रकाशरण् नत्वविषये प्रश्नः। कोऽपि उत्तरं जानाति चेत् कृपया। पदान्तस्य नत्वं न भवति। किं भवति? पदान्तस्य नकारः नत्वं न भवति। समीचीनं, धन्यवादः महोदय। पदान्ते, पदस्य अन्त्यभागे नकारः अस्ति चेत् तस्य णत्वं न भवति। यथा रामान् अस्ति, रामान्, रामं रामौ रामान्, द्वितीया बहुवचनं, प्रापिणत्वं नास्ति, नकारः पदान्ते। अत्र कैश्चित् जनैः अत्रापि किञ्चित् दोषः कृतः वर्तते। तत्र भक्षयामि, भक्ष तत्तु दशमगणीयधातुः, क्रियापदमत्र चोरय इति अस्ति। भक्षयामहि यकारः भवेत् तत्र, भक्ष्य न केवलम् अभक्षामहि इति, अभक्षयामहि, भक्षयामहै, भक्षयेमहि। नमस्ते महोदय। नमस्कारः। हिण्डेतां पदस्य वाक्ये प्रयोगः कथं भवति? हिण्डेतां, शीला भगिनी। हिण्डेतामस्य प्रयोगः वाक्ये, वाक्यरचना। वृक्षौ हिण्डेतां। किं पुनः? द्वौ युवकौ भिक्षेतां, सोरि हिण्डेतां। द्वौ युवकौ हिण्डेताम्। हिण्डनम् इत्युक्ते किम्? तौ प्रातः हिण्डेतां। डिस्रेस्पेक्ट। तौ प्रातः हिण्डेतां। हिण्डेताम् इस् वाण्डरिङ्ग् महोदय। भ्रमति और अटति। डिस्रेस्पेक्ट। अटति, भ्रमति। तौ प्रातः हिण्डेतां। विल् दैट् बी ओके? तौ बालकौ, तौ किमपि, तौ बालकौ हिण्डेतां, युवकौ। अनन्तरम् अत्र प्रतिष्ठेत इत्यस्य
वाक्यं वाक्यप्रयोगः प्रतिष्ठेत प्रतिष्ठेत सुधीर महोदय वाक्यप्रयोगः कथं भवति वाक्यस्य उदाहरणं ददातु प्रतिष्ठेत अर्थः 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 कः भवति प्रतिष्ठान अर्थः कः प्रस्थान प्रतिष्ठान न प्रस्थानम् Sit mother, pratishtha, pratisthate, to sit. न प्रस्थानं तिष्ठेन प्रस्थानम् अत्र Prasthanam. सुरेश महोदय Pratistheta installed, right? प्रस्थानं किं भवति प्रस्थानं प्रस्थानमिति पूर्वं कृतमासीत् पूर्वस्मिन् वर्गे Gone, right? Mother. Prasthanam is the gone. yeah gone depart प्रस्थानं प्रस्थानं करोति इत्युक्ते अतः निर्गच्छति अतः गृहात् प्रस्थानं करोति गृहात् बालकः प्रस्थानं करोति इत्युक्ते बालकः गृहात् गन्तुम् आरम्भं करोति गमनस्य आरम्भः भवति तत् प्रस्थानम् इति अर्थः छात्राः विद्यालयं प्रतिष्ठेत छात्राः प्रतिष्ठेत छात्रः विद्यालयं प्रतिष्ठेत सम्यक् अस्ति छात्रः विद्यालयं प्रतिष्ठेत अत्र प्र उपसर्गपूर्वकः स्था धातुः अस्ति स्था वर्णनं करोतु स्था धातु स्था धातोः वस्तुतः मूलतः स्था धातोः लट्लकाररूपं कथं भवति स्था केवलं स्था स्थापयति तिष्ठति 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 मूलतः तु तिष्ठति एव तिष्ठति तिष्ठतः तिष्ठन्ति इति सामान्यरूपाणि सन्ति परस्मैपदरूपाणि स्था धातुः स्था तस्य परिवर्तनं भवति तिष्ठ इति रूपपरिवर्तनं पुनः रूपपरिवर्तनं कुत्र भवति चतुर्षु लकारेषु ये लकाराः सन्ति ये लकाराः चत्वारः लकाराः के सन्ति लट् लङ् लोट् विधिलिङ् चतुर्षु लकारेषु अस्य रूपस्य परिवर्तनं भवति यथा दृश् धातुः पश्य भवति कुत्र कुत्र भवति चतुर्षु लकारेषु लट् लङ् लोट् विधिलिङ् पश्यति पश्यतः पश्यन्ति अपश्यत् अपश्यताम् अनन्तरं लोट् लकारे कथं भवति पश्यतु विधिलिङ् लकारे किं भवति पश्येत् पश्येताम् इति भवन्ति भवेत् भवेतां भवेयुः पश्येत् पश्यतां पश्येयुः इति रूपपरिवर्तनं मूलरूपस्य मूलधातोः रूपपरिवर्तनं चतुर्षु लकारेषु भवन्ति यत्र भवति तत्र यथा स्था धातुः अपि तत्र तथैव तिष्ठति अतिष्ठत् इति लङ्लकारे
लोट् लकारे तिष्ठतु विधिलिङ् लकारे किं भवति? विधिलिङ् लकारे किं भवति? स्था धातोः रूपं किं भवति? पश्येत् स्था धातु तिष्ठेत् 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 इति भवति। परन्तु अन्येषु लकारेषु तस्य रूपपरिवर्तनं भवति। यथा अन्ये लकाराः अस्माभिः ज्ञायन्ते, यथा लट् लकारः भविष्यत्कालः यथा गमिष्यति, तथा अत्र स्था धातोः कथं भवन्ति रूपं? स्थास्यति, रूपपरिवर्तनं नास्ति तत्र इति ज्ञेयं सर्वत्र एषः एव नियमः। स्थास्यति, परन्तु लट् लङ् लोट् विधिलिङ् लकारेषु रूपपरिवर्तनं किन्तु इदानीम् अत्र विषयः अस्ति प्र उपसर्गपूर्वकस्था धातुः। स्था धातुः प्र उपसर्गपूर्वकं नास्ति चेत् यथा अनु इति उपसर्गः अस्ति, अनुतिष्ठति इति भवति रूपं। तत्र परस्मैपदमेव तिष्ठ स्था धातुः परस्मैपदी धातुः, तत्र अनु उपसर्गपूर्वकं पुनः परस्मैपदमेव तिष्ठति, तत्र अनुतिष्ठति इति। परन्तु प्र उपसर्गः अस्ति चेत् पूर्वं तत्र कदा किं भवति? आत्मनेपदत्वं प्राप्नोति। यथा प्रतिष्ठते, तस्य अर्थः अपि किं भवति? निर्गच्छति, ततः तस्मात् स्थानात् निर्गच्छति इति अर्थः। निर्गमनस्य आरम्भः भवति, डिपार्चर्। वाहनं प्रस्थानं करोति इत्युक्ते अर्थः कः? वाहनस्य निर्गमनं भवति तस्मिन् काले इति। प्रतिष्ठते प्रतिष्ठते इति आत्मनेपदम् अर्थः निर्गच्छति, प्रतिष्ठते। अनन्तरं लङ् लकारे अत्र किम् अस्ति? प्रातिष्ठत। तदा किं भवति? सामान्य नियमः, यथा उपसर्गं पृथक्कृत्य आदौ अतिष्ठत इति रूपं भवति आत्मनेपदस्य, लङ् लकाररूपम् अतिष्ठत यथा अमोदत इति, पुनः प्रकार प्र इति उपसर्गस्य योजनेन प्रातिष्ठत इति भवति, प्रातिष्ठत। पुनः अर्थः सः एव, अर्थः निरगच्छत्, निर्गमनम् अभवत् इति तस्य कस्यचित्। बालकः प्रातिष्ठत, बालकः देवालयं प्रतिष्ठत इत्युक्ते बालकः देवालयं प्रति निरगच्छत् इति अर्थः। अत्र लङ् लकारः प्रातिष्ठत, लोट् लकारः प्रतिष्ठताम्, विधिलिङ् लकारः प्रतिष्ठेत। तो लट् लङ् विधिलिङ् लोट् चतुर्षु लकारेषु स्थास्य प्रतिष्ठते इति तिष्ठ इति रूपपरिवर्तनं। परन्तु लृट् अस्ति चेत् कथं भवति रूपम्? अत्र लृट् भविष्यत्कालः, सामान्य भविष्यत्कालः लृट् अस्ति चेत् प्र प्लस् स्थास्यते, प्रस्थास्यते इति रूपम् इति रूपाणि अत्र भवन्ति। अत्र पूर्वमुक्तं केनचित् यथा प्रतिष्ठते इत्युक्ते वदति किम्? इन्स्टालेशन् संथिङ्ग्। सो तादृशार्थः कदा भवति? अत्र प्र प्लस् स्था, प्र इति उपसर्गयोजनेन स्था इति धातुः अस्ति, प्रस्था। परन्तु प्रति इति अपि एकः उपसर्गः। प्रति प्लस् स्था इति अस्ति चेत् तत्र प्रतिष्ठा इति भवति, प्रतिष्ठति तत्र प्रति इति उपसर्गः, प्र इति उपसर्गः नास्ति। प्र इति उपसर्गः अस्ति चेत् अस्य अर्थः निर्गमनं। प्रतिष्ठा
तत्र अर्थः अस्ति इन्स्टालेशन् और डिप्लॉयमेंट किमपि तत् प्रतिष्ठानम् अत्र अत्र प्रतिष्ठानं भवति अत्र प्रस्थानं भवति इति भेदः तत् प्रप्लस्था प्रस्थानम् अनन्तरं तस्य रूपाणि भवन्ति प्रतिष्ठते परन्तु प्रति इति उपसर्गः अस्ति चेत् तत्र प्रतिष्ठापनं न तु प्रतिष्ठापनं प्रतिष्ठानं न प्रतिष्ठापनं प्रतिष्ठा तत्र प्रतिष्ठा यत्र अस्ति तत्रापि प्रतिष्ठा प्रति इति उपसर्गः अन्यः उपसर्गः तत्र अर्थः भिन्नः डिप्लॉयमेंट इंस्टॉलेशन इति अस्तु कथं भवति प्रति प्लस तिष्ठति प्रतिष्ठति प्रति प्लस स्था धातु प्रतिष्ठापनं कथं भवति प्रति प्लस प्रतिष्ठति ओके सम्यक् प्रतिष्ठति प्रतिष्ठापनं तु अस्ति तत्र प्रति प्लस स्थापनं केवलं प्र इति उपसर्गः तत्र स्थापयति णजन्त अस्ति प्रतिष्ठापनम् अग्रे किञ्चित् अस्मिन् विषये एव एकं पाठं पठामः लेखनम् अनन्तरम् अग्रे सरामः अग्रे अस्माकम् अग्रिमविषयः भवति अग्रिमविषयः पाठपठनानन्तरम् अग्रिमविषयः अस्माकं भवति कर्मणि प्रयोगः अग्रे किञ्चित् का पठितुमिच्छति अहं पठामि पुरा स्थानेश्वरी अग्रे पूर्वं प्रथमः पाठः कथमः पाठः विंशः पाठः श्रीहर्षः पुरा स्थानेश्वरे श्रीहर्षवर्धनो राज्यं पालयत् आदौ विंशः पाठः अत्र अर्थः कः विंशः इत्युक्ते किम् विंशति संख्या अत्र संख्येयः संख्या इत्युक्ते प्रथमः द्वितीयः यथा भवति तथा अत्र विंशः इत्युक्ते तत्र विंशतितमः अत्र विंशतितमः तस्य विकल्परूपमस्ति यथा एकविंशतितमः द्वाविंशतितमः त्रयोविंशतितमः इति तम इत्यस्य योजनेन तत्र संख्येयपदं भवति तत्र मीन्स् 21st 22nd 23rd इति परन्तु तस्य विकल्परूपाणि अपि सन्ति विकल्पं मीन्स् अल्टर्नेटिव् फार्म् यथा विंशतितमः तस्मिन् स्थाने विंशः इत्यपि प्रयोगः शक्यते अत्र विंशः एकविंशः द्वाविंशः त्रयोविंशः इत्यपि तत्रापि अन्यत्रापि त्रिंशत्तमः तत्रापि त्रिंशः इत्यापि शक्यते अत्र विंशः दिस् इस् शॉर्ट फॉर्म instead of saying विंशतितमः which means 20th you can use विंशः shortcut this is not विंशतिः विंशतिः is 20 but विंशतितमः 21st for the same thing we are using विंशः
श्रीहर्ष न पुरा स्थानेश्वरे श्रीहर्षवर्धनो राज्यम् अत्र पदयोः मेलनम् अस्ति अत्र वर्णयोः मेलनं राज्यम् अपालयत् राज्यम् अपालयत् इति राज्यम् अपालयत् इति अस्ति अत्र छेदनं क्रियते चेत् पदयोः राज्यम् अपालयत् पुरा स्थानेश्वरे श्रीहर्षवर्धनः हर्षवर्धनो इत्युक्ते हर्षवर्धनः तत्रापि सन्धिः अस्ति हर्षवर्धनः राज्यम् अपालयत् अत्र क्रियापदं किम् अस्ति पालयति अपालयत् इति क्रियापदम् अस्ति अत्र रूपस्य दर्शनेन अथवा रूपस्य ज्ञानेन अस्माकं धातुज्ञानं भवेत् धातुः कस्मिन् गणे अस्ति गणः कः अत्र अपालयत् इत्यस्ति चेत् गणः कः इति बोधः भवति अत्र चुरादि दशमगणः यथा चोरयति य इति अस्ति पालय चोरय इति चोरयति अचोरयत् अपालयत् इति तो लट् लकार रूपं कथं भवति पालयति सामान्यतः चुरादिगणीय धातवः सर्वे उभयपदी धातवः इत्यपि इति कारणात् पालयते इत्यपि रूपं भवति आत्मनेपदी प्रयोगः भवति चेत् आत्मनेपदप्रयोगः परन्तु अत्र अपालयत् इति परस्मैपदी प्रयोगः वर्तते अत्र पुरा स्थानेश्वरे श्रीहर्षवर्धनः स्थानेश्वरे इति किम् अस्ति स्थानस्य नाम नगरस्य नाम पुरा पूर्वं स्थानेश्वरे श्रीहर्षवर्धनः राज्यम् अपालयत् अत्रापि अपालयत् केवलं साइड नोट यथा राज्यं पालयति राज्यं परिपालयति इति वयं जानीमः अर्थः कः इति परन्तु स्मरणे आगच्छति यथा उपसर्गयोजनेन अर्थभेदः भवति कदाचित् यथा गच्छति अनुगच्छति अनुतिष्ठति अनुसरति सरति अनुसरति अनन्तरं सम्पूर्ण अर्थभेदः भवति अर्थपरिवर्तनं यत्र तिष्ठति प्रतिष्ठते तत्र अर्थपरिवर्तनं भवति रमते विरमति अत्रापि पालयति अत्र धातोः अत्र क्रियापदस्य परिपालयति अस्य अर्थः अपि प्रायः समानः भवति परिपालयति इति सम्यक् परितः परिपूर्णतया पालयति इति परिपालयति तत्र अर्थविशेष अर्थस्य विशेषत्वं वैशिष्ट्यं सूचयति परन्तु अर्थभेदः कथा भवति प्रति इति उपसर्गयोजनेन प्रतिपालय पालयति इत्युक्ते केवलं परिपालनं करोति रक्षणं करोति इति अर्थः रक्षति परन्तु प्रतिपालयति प्रति उपसर्गस्य योजनेन अर्थ भिन्नः अर्थः भवति प्रतिपालयति इत्युक्ते निरीक्षते निरीक्षणं करोति प्रतीक्षणं करोति प्रतीक्षणं जानन्ति सर्वे प्रतीक्षा सर्वे जानन्ति anybody not knowing what is the meaning of pratiksha everybody knows okay so wait so सः अर्थः प्रतिपालयति पदस्य अर्थः प्रतिपालयति इत्युक्ते निरीक्षते प्रतीक्षते so I am using ikshate because that is the atmanepadi ikshadatu ikshate
निरीक्षते प्रतीक्षते इति अर्थः भवति प्रतिपालयति प्रति उपसर्गस्य योजनेन अर्थः भिद्यते तत्र ओके सो जस्ट फॉर योर इन्फॉर्मेशन राज्यम् अपालयत् इत्युक्ते रक्षति अग्रे महोदय सुरेश महोदय अग्रिम द्वितीयं वाक्यं पठतु सः बाल्ये यौवने च बहून् क्लेशान् अन्वभवत् बहून् क्लेशान् अन्वभवत् अत्र क्रियापदं किम् अन्वभवत् अन्वभवत् धातुः भूधातुः अत्र पुनः अनुप्लस् अभवत् लङ्लकारः बहून् केशान् अन्वभवत् बहून् बहून् इति रूपं किम् अस्ति वचनं लिङ्गम् अव्ययम् क्लेशान् क्लेशमिति नपुंसकलिङ्गं बहुवचनं बहून् अपि इति नपुंसकलिङ्ग बहुवचनं केशान् इति तदस्य लिङ्गं किम् महोदय पुल्लिङ्गं द्वितीया विभक्तिः बहुवचनं कर्मपदम् अस्ति अनन्तरं बहून् बहून् इस् विशेषणं महोदय समान लिङ्गवचन विभक्ति समानं भवति आं महोदय तो क्लेशान् पुल्लिङ्गं यथा रामान् अस्ति तथा क्लेशान् अस्तु अर्थः ज्ञायते अस्य इति अहं मन्ये तो सः बाल्ये यौवने च बहून् क्लेशान् अन्वभवत् so everybody understands the meaning of this sentence I assume if you do not understand please ask otherwise we are just going ahead with the because these are simple ones simple words this is I didn't understand the meaning of Kleshan Anubhavat? Saha Bale Jevani, you're also there if you have any difficulty understanding the meaning or any word, please ask. Saha Bale Yavane, what is Yavanam? That is youth. Yuvaka Avastha. युवावस्था तरुणावस्था तारुण्यम बाल्यावस्था बाल्ये यदा बालकः भवति तदा बाल्यं बाल्ये यौवने च बहून् क्लेशान् क्लेशः इत्युक्ते किं क्लेशः पीडा कष्टम् इति क्लेशः कष्टम् अनुभवति किं जानति किल experience. Yeah, somebody asked. Who was asking? Did not understand. Nirmala Bhagini. Nirmala. So anubhavati, you know that. Yeah. So anubhavati tasyeva bhutakala rupam asti anubhavat. Yeah, that I didn't know the meaning of klesha. Klesha kashtam. Kashtam. Okay. Dhanyavad. Okay, agree. Next one. पिता प्रभाकरवर्धनः अम्रियत क्रियापदं किम् अत्र अम्रियत क्रियापदम् अम्रियत धातुः मृदा अत्र मृद् धातुः अत्र तो बट एनीवे सो अत्र लङ् लकारः कः लङ् लकारः
One second, somebody is messaging. So amriyati amriyata इत्यस्य अर्थः कः भवति? दिवंगता तस्य मरणम् अभवत्. मरणम् अभवत्. What is that? Pita is dead. Dead. पिता इज डेड. पिता तस्य नाम अस्ति प्रभाकरवर्धनः. तस्य मरणम् अभवत्. अम्रियत, सः मृतवान्. अत्र अम्रियत इति क्रियापदस्य पदं किम् अस्ति? अत्र आत्मनेपदं परस्मैपदम्? आत्मनेपदं. बिकास् लुकिंग एट द रूपं यू शुड नो, राइट? लाइक अमोदत, अत्र यत्र त इति अत्र त इति अत्र व्यञ्जनम् अस्ति लाङ्लकाररूपे, तदा किं भवति? प्रायः तत्र परस्मैपदं भवति. अत्र अम्रियत, अत्र अन्ते अकारः अस्ति इति कारणात् तत्र आत्मनेपदीरूपम् अम्रियत. तदा लट्लकारे रूपं किं भवति? म्रियते. म्रियते. मोदते अमोदत भवति. म्रियते अम्रियत. यथा जायते इति अपि रूपमस्ति. जनधातुः जायते, अत्र मृधातुः म्रियते अम्रियत इति लङ्लकाररूपम्. अनन्तरम् अग्रे. माता पत्युः चिताम् अधिरुह्य सहगमनम् अकरोत्. माता पत्युः चिताम् अधिरुह्य सहगमनम् अकरोत्. अकरोत् इति क्रियापदम्. So that everybody knows, I think. अकरोत्, you know. धातुः कः अत्र? अकरोत्. कृ धातुः अकरोत्. अकरोत्. किम् अकरोत्? सहगमनम् अकरोत्. सहगमनम् अकरोत्. सहगमनम् अकरोत्. का सहगमन अकरोत्? माता पत्युः. माता अकरोत्. माता इति कर्तृपदम्. माता सहगमनम् अकरोत्. कथं सहगमन अकरोत्? चिताम् अधिरुह्य. चिताम् अधिरुह्य सहगमनम् अकरोत्. कस्य चिताम् अधिरुह्य? कस्य चिता? पत्युः. पत्युः चिताम् अधिरुह्य सहगमनम् अकरोत्. Is the meaning understood? What is the अधिरुह्य? So Mata, everybody knows, I think. Patyuh is Shashti Vibhakti Ekavachanam. Patyuh इत्युक्ते भर्तुः. अनन्तरं चिताम्. What is चिताम्? Fire. P-Y-R-E. P-Y-R-E. Fire. Fire. Where the fire will be. What is Adhiruhya? Adhiruhya. No, if you think of Adhirohanam, you know. Adhirohanam is... It is going on. Yeah. Adhiruhya means climbing up. Rohanam. Arohanam. Adhirohanam.
इदानीं and Patyu is what? Patyuhu is she fell Patyuhu. पत्युः कस्य चिता अस्ति? पत्युः चिता अस्ति। पत्युः चिता। Patyu means what is the meaning? पति तस्य पति शब्द पति शब्दस्य षष्ठी विभक्ति एकवचनं षष्ठी यथा रामस्य भवति रामस्य अथवा पतिः पदस्य पत्युः पति शब्दस्य षष्ठी विभक्ति एकवचनं पतिपदस्य पतिः प्रातिपदिकं किम् अस्ति? पति पति इकारान्त पुल्लिंग शब्दः यथा अन्यः शब्दः कथम् अन्य प्रातिपदिकं तथा इकारान्त प्रातिपदिकं किं पुल्लिङ्गं हरि मुनि तस्य षष्ठी विभक्ति कथं भवति? एकवचनं हरि मुनि हरेः मुनेः परन्तु पति शब्दस्य भिन्न रूपम् अस्ति। पति शब्द एक विशेष शब्दः पति शब्दः तस्य षष्ठी विभक्ति पतेः इति नास्ति पत्युः पत्युः Soumya Bhagini, you want or anybody here? Suryakumar, you want to add anything to this Pati about Pati, which we have discussed probably in our Tuesday discussions or Wednesday? Remember, what is the speciality about this Pati, so that everybody should know this. It's like ending with ti, vyakti, like that. No, that is ikaranta. Ikaranta pullinga pati shabdah. यथा हरि शब्दः अस्ति परन्तु हरि मुनि शब्दस्य विषये तत्र हरेः मुनेः इति रूपं भवति परन्तु अत्र पति शब्दस्य पत्युः इति अस्ति पतेः इति नास्ति पतेः इति रूपं कदा भवति ये पूर्वं चर्चितमस्ति अस्माकं बुधवासरस्य मेलने बहुवारं चर्चितमस्ति कुमारी भगिनी यथा रामरक्षा स्तोत्रस्य एक स्तोत्रमपि श्लोकमपि उद्धृत्य तत्र विवरणं दत्तमासीत् सीतापति रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः इति सीतायाः पतये नमः तत्र सीतायाः पतये इति चतुर्थी विभक्ति परन्तु पति शब्दं पश्यामश्चेत् तत्र पतये इति नास्ति दर्शयामि अत्र कुत्र अस्ति पति शब्दः अत्र पति अत्र सीतायाः पतये नमः अत्र पत्ते इति अस्ति पत्ते अत्र पतये इति विकल्परूपं कदा भवति केवलं समस्तपदानां प्रयोगे समस्तपदम् अस्ति चेत् यथा सीतापतिः सीतापति तदा पतये इति प्रयोगः भवति पतये इति अन्यथा केवलं पति शब्दस्य समस्तपदं नास्ति चेत् केवलं पत्ते इति यथा पत्युः अस्ति पत्युः पंचमी षष्ठी पत्युः अस्ति पत्युः परन्तु पतेः इति कथं भवति पतेः इति समस्तपदानां प्रयोगे यथा सीतापतिः अस्ति चेत् समस्तपदं तत्र सीतापतेः इति कर्तव्यं प्रयोगः न तु सीतापत्युः इति अवगतम्
यथा उमापतिः अस्ति, उमापतिः अस्ति चेत् तत्रापि उमापतेः इति पञ्चमी षष्ठी उमापतेः इति भवति, उमापत्युः इति नास्ति। उमायाः पत्युः इति कर्तव्यं, यथा समस्तपदं नास्ति चेत् तदा उमायाः पत्युः। If they are separate words like Uma and Pati, then a husband of Uma, if you want to say, then you can use Umayaha Patyuhu. Umayaha Patye, Umayaha Patya, Umayaha Patyuhu. But if it is a single compound word, Samastapadam, Uma Pati, then it is a single word. Then Panchami Shashti and all these, they take the second Vikalpa Rupam, that like Umapatehe, that becomes Shashti Panchami. Umapataye, that is Chaturthi Bhakti. Okay? Suresh Mohoday, understood? Mहोदय. So atrapi patyuh iti ek separate padam. This is not a samasta padam atra. Yatha umapati, sitapati, ramapati iti nasti atra. Kevalam patyuh. So we are using this first form, patyuh. So mata patyuh means pati shabdasya paryaya padam kim asti? Husband. Bharta. भर्ता पदस्य षष्ठी विभक्ति रूपम किम? यथा पिता अस्ति, पिता पदस्य षष्ठी विभक्ति रूपम किम? भर्तुः। माता भर्तुः चिताम अधिरुह्य इत्युक्ते आरुह्य सहगमनम् अकरोत्। अत्र अधिरुह्य इत्यस्य रूपं किम् एतत्? कीदृशरूपम् अस्ति? ल्यप् प्रत्यय। अन्यत् उदाहरणं किं ल्यप् प्रत्ययस्य प्रत्ययान्तपदस्य? आगम्य लेबन्त आगत्य अवगत्य सहगमनम् अकरोत्। What is सहगमनम्? So hope everybody knows. Everybody knows what happened here in this sentence, in the story. Yes. So she jumped into the fire basically. अनन्तरम् अग्रे ततो ज्येष्ठं भ्रातरं राज्यवर्धनं कश्चन सामन्तराजः वञ्चयित्वा अदातयत्. ततः again this visarga changing to o here tato, like here it was Harshavardhano. Similarly tatah ज्येष्ठं भ्रातरं राज्यवर्धनं कश्चन सामन्तराजः वञ्चयित्वा अघातयत्. Basically again if we first look at aghatayat, that is the kriyapadam aghatayat. So ghatayati, what is ghatayati? Ghatayati artha ka? Hurting. It could be killed also. Hurting, ghatati. So yatha Bhagavad Gitaayam bhavati kam ghatayati hanti kim. So ghatayati killed. ततः ज्येष्ठं भ्रातरं राज्यवर्धनं कश्चन सामन्तराजः वञ्चयित्वा अघातयत् killed. So कः अघातयत्? कः कम् अघातयत्? सामन्तराजः ज्येष्ठभ्रातरम् अघातयत्. सामन्तराजः
ज्येष्ठं भ्रातरम् अघातयत् तस्य भ्रातुः नाम किम्? ज्येष्ठभ्रातुः राज्यवर्धनः। पितुः नाम किम्? प्रभाकरवर्धनः। प्रभाकरवर्धनः। अस्य नाम अस्ति श्रीहर्षवर्धनः। अस्य अस्माकं कथानायकस्य नाम श्रीहर्षवर्धनः। अनन्तरं पितुः नाम प्रभाकरवर्धनः। भ्रातुः नाम राज्यवर्धनः। कश्चन सामन्तराज, सामन्तराजस्य इदानीं नाम न अवगतम्, अत्र न ज्ञायते इति कश्चन somebody, तत्र निर्धारणं नास्ति चेत् कः इति न ज्ञायते चेत् तस्य कश्चन इति वदामः। कश्चन चिच्चन प्रयोगः। कश्चन सामन्तराजः कथम् अघातयत्? अत्र पुनः वञ्चयित्वा। वञ्चयित्वा इत्युक्ते वञ्चनं कृत्वा, शाठ्यं कृत्वा, वञ्चनं, वञ्चनं cheating. Deceit. deceit. सामन्तराजः means is a name, no? Samantaraj is a name. name. No, it's not a name. It's one of the sub kingdoms kind of. Yeah. Samantaraj. Samanta is like some small king reporting to him. Yeah. Under him. Under whom? Under Prabhakaravardhana. Prabhakaravardhana इदानीम् अम्रियत. प्रभाकरवर्धनः महान् राजा आसीत्। तस्य राज्ये अन्ये बहवः राजानः आसन्, सामन्तराजाः। सामन्त means small ones who are under him. Prabhakaravardhana was like an emperor, Chakravarti. सामन्तराजः वञ्चयित्वा अघातयत् राज्यवर्धनम्। वञ्चयित्वा, what is वञ्चयित्वा? वञ्चना इति जानन्ति? वञ्चना। Vanchana is basically like a druham kritva, means deceitfully, deceived him, Yeah, ghatayat. Okay, next one. Sodaryaha Rajyashriyah Patihi Shatruna Saha Yuddham Kutva Pranan Atyadaya. Sodaryaha. Again, what is the Vyapadam kim asti atra? Atyajat. Atyajat. Kaha atyajat? Kim atyajat? प्राणान् अत्यजत्। प्राणान् अत्यजत्। कः? कः अथवा का? कः प्राणान् अत्यजत्? राज्यश्रेयः पति सोदर्याः। कर्तृपदं किम् अत्र? कश्चन सामन्तराज्य। सामन्तराज्य राज्यश्रेयः पतिः। हाँ, सामन्तराज्य is over. That is the previous one. Samantarajya story is over. Now the next one.
प्राणान् अत्यजत् कः प्राणान् अत्यजत् वाट् इस् द कर्तृपदम् राज्यश्रेयः पतिः ओके परन्तु अत्र कर्तृपदं किम् राजश्रियः पतिः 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 प्राणान् अत्यजत् so you look at the what is in the prathama vibhakti asti patihi patihi प्राणान् अत्यजत् so note that pati is त्यजत अत्यजत means he is abandoned. He abandoned what? Abandoned the pranan. Pranan. Note that pranan is generally used in bahuvachanam. Bahuvachane prayogat prana. Because asmakam pancha pranaha bhavanti. The pranan त्यजामः प्राणान् धरामः इत्येव प्रयोगः भवति न तु प्राणम् इति पंच प्राणाः सन्ति इति प्राणान् अत्यजत् कः प्राणान् अत्यजत् पतिः प्राणान् अत्यजत् कस्य पतिः सः राजश्रियः राजश्रियः पतिः राजश्रियः इति विभक्तिः का अत्र राज्यश्रियः राजश्रियः विभक्तिः का षष्ठी श्रीः इति पदं श्रीः तस्य षष्ठी लक्ष्मीः अस्ति श्रीः राज्यश्रियः राज्यश्री इति तस्याः नाम कस्याः नाम सोदरी सोदरी इत्यापि अत्र षष्ठी विभक्ति सोदर्याः कस्याः सोदरी हर्षवर्धनस्य सोदरी तस्याः राज्यश्रियः तस्याः नाम राज्यश्रीः तस्याः पतिः प्राणान् अत्यजत् इत्युक्ते सः अपि अम्रियत कथम् अम्रियत तस्यापि मरणम् अभवत् युद्धं कृत्वा तेन सह शत्रुणा सह युद्धं कृत्वा प्राणान् अत्यजत् शत्रुणा any question here by anybody any about any word here under Shodaryah Rajashri name Rajashri is the name yeah Rajashri is the name and Shodaryah is Sodari Rajashri Sodari is Bhagini सहोदरी और सोदरी भगिनी तस्याः पतिः शत्रुणा सह युद्धं कृत्वा प्राणान् अत्यजत् ओके अग्रे राज्यश्री महता दुःखेन विमूढा वनम् अगच्छत् राज्यश्री पुनः सा सोदरी भगिनी महता दुःखेन विमूढा वनम् अगच्छत् सा वनम् अगच्छत् राज्यश्री भगिनी वनम् अगच्छत् किमर्थं वनम् अगच्छत् येन कारणेन सा तस्याः पतिः हतः प्राणान् त्यजत् इति कारणात् सा विमूढा वनम् अगच्छत् कुत्र अगच्छत् वनम् अगच्छत् विमूढा व्हाट इज विमूढा she was unconscious disturbed distressed vimudha and also kena vimudha dukkhena vimudha katham dukkhena vimudha कीदृश दुःखेन विमूढा महता दुःखेन विमूढा महता दुःखेन अत्र महता पदस्य वचनं किं लिङ्गं किं विभक्तिः तृतीया लिङ्गं वचनं स्त्रीलिङ्गे
So how does it become Tritiya? Huh? Anybody? सुपुरुष महत् महत् सौम्या भगिनी दुःखः पुरुष पुल्लिङ्गे एकवचनं महोदय महता विमूढा विशेषणम् अस्ति विशेषणं महता पदं विशेषणमस्ति दुःखेन इति पदस्य विशेषणम् राज्यश्रीः महता दुःखेन विमूढा महत् इति दुःखम् इति नपुंसकलिङ्गपदम् हा दुःखं नपुंसकलिङ्गपदं दुःखेन इति पदस्य विशेषणमस्ति महता यथा भवता इति भवति भवत् पदस्य तृतीयाविभक्ति एकवचनं भवता तथा महता महत् महता तकारान्त विशेषणमस्ति तकारान्त पुल्लिङ्ग महान् इति भवति महान् महान्त महान्त यथा भवान् इति अस्ति किञ्चित् भेदः अस्ति रूपेषु महान् महान्तो महान्तः अत्र पुल्लिङ्गे महान् नपुंसकलिङ्गे महत् अनन्तरं तृतीयाविभक्ति एकवचनं महता स्त्रीलिङ्गरूपं भवति महती यथा नदी शब्दवत् तत्र क्लेशः नास्ति महती एव नदी शब्दवत् परन्तु अत्र तकारान्त नपुंसकलिङ्गपदमस्ति महता महद्भ्यां महद्भिः एकवचनं दुःखेन इति पदस्य विशेषणं राज्यश्रीः महता दुःखेन विमूढा वनम् अगच्छत् का वनम् अगच्छत् राज्यश्रीः वनम् अगच्छत् तस्याः राज्यश्रीः पदस्य विशेषणमस्ति विमूढा ईदृशी आसीत् सा विमूढा आसीत् येन कारणेन अगच्छत् दुःखेन अगच्छत् दुःखेन विमूढा आसीत् सा ईदृशं दुःखमासीत् महद्दुःखमासीत् महता दुःखेन विमूढा वनम् अगच्छत् ओके अग्रे एवं क्लेशपरम्परा प्राप्तोऽपि श्रीहर्षः धैर्य नामुञ्चत् एवं क्लेशपरम्परां प्राप्तः अपि श्रीहर्षः धैर्यं तत् धैर्यम् अस्ति मुद्राम् एवमस्ति धैर्यं न अमुञ्चत् नामुञ्चत् न अस्ति नास्ति तथा न अमुञ्चत् क्रियापदमस्ति अमुञ्चत् मुचि धातुः मुचि यत्र मोक्षः इति अस्ति तद् मुच् मुञ्चति मुञ्चति इति लट्लकार धैर्य छोड़ा नहीं हाँ न अमुञ्चत् एवं क्लेशपरम्परां प्राप्तः अपि श्रीहर्षः धैर्यं न अमुञ्चत् अत्र किमस्ति क्लिष्टपदं किम् अस्ति क्लेशपरम्परां one by one coming kleshas. Yeah. With that also he did not left his Okay, so simple questions here. Amunchat iti kriyapadam kaha na amunchat kaha na amunchat श्रीहर्षः न अमुञ्चत् किं न अमुञ्चत् धैर्यं इदानीं प्राप्तः इति पदमस्ति प्राप्तः पदं कीदृशपदमस्ति तान्तरूपम् अत्र विशेषणरूपेण प्रयुक्तः कस्य विशेषणं प्राप्तः श्रीहर्षः
श्रीहर्षः प्राप्तः प्राप्तः इति श्रीहर्षः पदस्य विशेषणं श्रीहर्षः प्राप्तः अस्ति means he is the one who got something. Prapta means who got something. Prapta, or you can say praptavan. In place of prapta, you can say praptavan. Sriharshaha praptavan api. He begot something. What did he get? He is the one who has got. What is the one he has got? Kim praptavan? Klesha parampara. Klesha paramparam praptavan. So prapta is like a gataha, krutaha in that. So like you can say gatavan in that place. In some places you can substitute like van with where there is a kta. Tavatu you can replace for kta, but not everywhere. Saha devalayam gatavan, you can also say saha devalayam gataha, but not everywhere you can do that. But we'll discuss that when we discuss karmani prayoga. So Sriharshaha klesha paramparam praptaha api dhairyam na munchat. Okay, next one. धीरः वीरः श्रीहर्षः सर्वान् अपि शत्रून् जेष्यामि इति प्रतिज्ञां कृत्वा महता सैन्येन सहितः दिग्विजयाय प्रतिष्ठत. दीर्घा पंक्तिः. धीरो वीरः श्रीहर्ष धीरः वीरः श्रीहर्षः तत्र सर्वान् अपि शत्रून् जेष्यामि इति प्रतिज्ञां कृत्वा महता सैन्येन सहितः दिग्विजयाय प्रातिष्ठत. क्रियापदं प्रातिष्ठत. पुनः इदानीमेव दृष्टं प्रातिष्ठत इति सा धातुः प्र उपसर्गपूर्वकम् आत्मनेपदं भवति. प्र अतिष्ठत प्रातिष्ठत. प्रातिष्ठत इत्युक्ते निरगच्छत्, निर्गमनम् अकरोत्. कः प्रातिष्ठत? श्रीहर्षः. कीदृशः श्रीहर्षः? धीरः वीरः. धीरः वीरः. धीरः यस्य धैर्यम् अस्ति सः धीरः, यस्य वीर्यम् अस्ति सः वीरः. धीरः वीरः श्रीहर्षः तस्य विशेषणं भूतर्विशेषणं. भूतर्विशेषणं. श्रीहर्षः प्रातिष्ठतः. प्रातिष्ठत. किमर्थं प्रातिष्ठत? दिग्विजयाय. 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 दिक् all this. दिशः जेतुं. दिशाः जेतुं प्रातिष्ठतः. प्रातिष्ठत. पुनः केन सहितः प्रातिष्ठत? सैन्येन सह. सैन्येन सह. ईदृशेन सैन्येन सह? महता. सर्वानपि शत्रून् जेष्यामि. कीदृशेन सैन्यं कीदृशमासीत्? महत् सैन्यमासीत्. महता सैन्येन सह. अत्र महता इति लिङ्गं वचनं भवति. सैन्यमिति नपुंसकलिङ्गं. महत् सैन्यं. तृतीया एकवचनं इति सैन्येन सह दिग्विजयाय प्रातिष्ठत. किं कृत्वा प्रातिष्ठत? प्रतिज्ञां प्रतिज्ञां कृत्वा. ईदृशी प्रतिज्ञा?
सर्वानपि शत्रून् जेष्यामि जेष्यामि सर्वान् अपि शत्रून् जेष्यामि तत्र तस्मिन् तत्र उपवाक्यमस्ति तत्र तस्मिन् वाक्ये क्रियापदं किमस्ति जेष्यामि तस्य लकारः कः लृट् लकार लृट् लकारः भविष्य लृट् लकारः तस्य धातुः कः जी धातु जी प्रतिज्ञां कृत्वा जेष्यामि इति प्रतिज्ञां कृत्वा दिग्विजयाय प्रातिष्ठते ओके ओके अग्रे नृपान् जयत अत्र पदच्छेदनं कथं नृपान् अजयत् नृपान् अजयत् अत्रापि धातुः कः अजयत् इति अजयत् इति क्रियापदं धातुः समान यथा जेष्यामि तत्र धातुः जी जी ह्रस्वजिका ह्रस्व इक् इ जी नृपान् अजयत् नृपान् अजयत् इति नृपा सर्वे पराभूताः अभवन् अस्य अयं जयं प्राप्तवान् नृपान् अजयत् सः श्रीहर्षः अनन्तरं किम् अकरोत् अग्रे शत्रून् ध्वंसयत् शत्रून् अध्वंसयत् शत्रून् अध्वंसयत् अत्र नकारः अत्र व्यञ्जनं शत्रून् नृपान् अजयत् शत्रून् अध्वंसयत् अध्वंसयत् इति अर्थः कः नाश किया हरा दिया किल नाश किया अनाशयत् नाशनम् अकरोत् अनाशयत् अध्वंसयत् ध्वंसनम् अकरोत् ध्वंसः ध्वंस इत्युक्ते नाशः अनन्तरम् अरण्ये सोदरीं राजश्रियं लब्ध्वा तया सह राजधानीम् आगच्छत् अरण्ये सोदरीं राज्यश्रियं लब्ध्वा तया सह राजधानीम् आगच्छत् समीचीनम् लब्ध्वा स्वान्तरूपं लब्ध्वा गत्वा पीत्वा अरण्ये कां लब्ध्वा अत्र क्रियापदमस्ति आगच्छत् कः आगच्छत् राजधानी कः आगच्छत् हर्षवर्धन आगच्छत् कुत्र आगच्छत् राजधानीम् आगच्छत् कया सह सोदर्या सह अत्र तया सह इति अस्ति तया सह आगच्छत् सोदरीं राज्यश्रीम् अरण्ये लब्ध्वा राजधानीम् आगच्छत् राजधान्याः नाम किम् कैपिटल सिटी तस्य नाम किम् हर्षवर्धनस्य राजधानी उपरि आसीत् कथायां स्थानेश्वरः स्थानेश्वरनगरं तस्य ओके अनन्तरं राजश्री इज ए भगिनी ऑफ हर्षवर्धन ओके अनन्तरं वैभवेन सिंहासनम् आरोहत् सिंहासनम् आरोहत् किम् आरोहत् कः आरोहत् हर्षवर्धनः किम् आरोहत् सिंहासनम् आरोहत् कथम् आरोहत् वैभव
So note the usages here, like how the vaibhavena is used. Like vaibhavena atra vibhakti ka atra. नपुंसकलिङ्ग No, vaibhava iti pullinga, but here vibhakti tritiya. Tritiya vibhakti, how do we use? Again, like little bit of karakam again. Vaibhavena. Tritiya vibhakti is used how? Generally. वैभवेन सह Yeah, but here there is no sir. I mean, vaibhavena arohat. So he is. So what it is doing now? Suppose if I say am hastena khadami, and tatra upakaranam asti. Atra upakaranam nasti. With Vaibhava. With vaibhava. Atra upakaranam nasti. So what is it actually indicating here? What? Suppose it is an English word in English sentence. He was coronated in a grand way. the grand manner. With pride. No, that's I'm trying to use some. and show With He was coronated grandly. That's a grandly. That's it. So what is grandly there? Adverb. Adverb. Atrapi atra vaibhavena is being as a adverb. Is a kriya visheshan. Kriya visheshan. Arohat is kriya padam. Tasya visheshan. Tasya visheshan is kriya visheshan. Means it is describing how the kriya happened. How the kriya happened. So it's a kriya visheshan. Okay, and two more sentences. Oh, there are more. Okay. So, yeah, there are small ones. Can finish it. Bharatadeshasya. इतिहासे भारतदेशस्य इतिहासे श्रीहर्षः प्रसिद्धः राजा. भारतदेशस्य इतिहासे श्रीहर्षः. So I don't think any problem here. प्रसिद्धः जनप्रियः अथवा ज्ञातः सर्वैः ज्ञातः प्रसिद्धः राजा. So note that here there is a word raja. Okay. So what is the pratipadikam of raja? Rajan. Rajan. Okay. Rajan is the pratipadikam. But here if you see here there is a samanta raja, not samanta raja. Note the difference. Why is the difference? Samastapadam. Samastapadam. There is another usage in Sanskritam. Yatha pati. In case of pati, there is some special rule. Tathaiva atrapi. There is a vishesha prayoga vartate. Rule means it is not a rule. Because there is a prayoga, there is a rule. So vishesha prayoga rajan padasya vishepi. Yada rajan padam समस्तपदे वर्तते तत्र अकारान्तः भवति सामान्य राम अथवा बालकपदवत् तस्य रूपाणि भवन्ति. सामन्तराजः महाराजः तत्र महाराज इति प्रातिपदिकम् अकारान्त तथा रामशब्दवत्. परन्तु केवलं पार्थक्येन राजन् पदस्य प्रयोगः भवति चेत् तदा राजन् राजा इति तस्य रूपाणि भवन्ति. राजा राजानौ राजानः राजानं राजानो राजान् इति तस्य रूपाणि भिन्नानि भवन्ति तत्र राजा इति. परन्तु समस्तपदमस्ति चेत् सुलभम्. महाराज इति महाराजः सामन्तराजः दशरथराजः अकारान्त समस्तपदम्. So these are like some trick things, some usages like this. If you know, it will be easy for you to use them. Whereas
If you want to remember the forms of Raja, great. Go. For example, Shashti Bhakti like Rajnyaha. But if you can't remember, you can just substitute that with a Samasta Padam. Instead of saying Raja, you say Maharaja, then it becomes Maharajasya. So easy to remember, easy to use. Okay, next. Saha धर्मेण प्रजाः अपालयत्. सः धर्मेण प्रजाः अपालयत्. अपालयत् कीदृशपदं? लकारः लङ्लकारः. अपालयत् पालनम् अकरोत्. कः अपालयत्? श्रीहर्षः. अत्र प्रजाः इति पदमस्ति. लिङ्गं वचनं विभक्ति? षष्ठी विभक्ति. षष्ठी द्वितीया विभक्ति. द्वितीया बहुवचन. बहुवचन. प्रातिपदिकं किम् अस्ति अत्र? प्रजा. आकारान्त स्त्रीलिङ्गपदमस्ति. यथा उमा रमा पदानि सन्ति तथा आकारान्तपदस्य स्त्रीलिङ्गपदस्य बहुवचनं द्वितीया विभक्ति भवति. उमाः रमाः तथा प्रजाः. किं सः धर्मेण प्रजाः अपालयत् इत्युक्ते प्रजाजनान् अपालयत्. ये प्रजाः सन्ति तस्मिन् राज्ये तान् अपालयत्. ओके, अग्रिमं वाक्यं. सर्वः अपि जनाः सुखिनः अभवन्. सर्वः न, सर्वे अपि. सर्वे अपि जनाः सुखिनः अभवन्. सुखिनः अभवन्. सुखिनः इति पदस्य रूपं किम्? लिङ्गवचन विभक्ति प्रातिपदिकं. जनाः इति विशेषणपदं. विशेषणपदं. तस्य प्रातिपदिकं किं? सुखिनः इति. जनाः इति पुल्लिङ्ग प्रथमा विभक्ति बहुवचनम् अस्ति इति कारणात् सर्वे अपि तथैव. सर्वे पदमपि पुल्लिङ्ग प्रथमा बहुवचनं. जनाः पदस्य विशेषणं. सुखिनः अपि विशेषणं. सुखिनः इदानीं जानीमः जनाः पुल्लिङ्ग प्रथमा बहुवचनं. परन्तु प्रातिपदिकं किं? सुखिनः. सुखिन् नकारान्त. तथा विद्यार्थिन् योगिन् सुखिन्. सुखी इति एकवचनं प्रथमा. सुखी सुखिनौ सुखिनः. ओके, नेक्स्ट. धार्मिकः अयम्. धार्मिकः अयं नृपालः सर्वान् धर्मान् समदृष्ट्या अपोषयत्. अपोषयत्. अपोषयत् इति क्रियापदं. पोषयति. पोषयति मीन्स् पालयति. पोषणं करोति. नर्चर्स्. नृपालः, पुनः नृपालः नरपालः राजा धार्मिकः आसीत्. सर्वान् धर्मान् समदृष्ट्या अपोषयत्. समदृष्ट्या विभक्तिः स्त्रीलिङ्गम्. लेबन्तपदं स्त्रीलिङ्गम्. लेबन्तपदानि अव्ययानि भवन्ति.
So एतत् किमस्ति? समदृष्ट्या अपोषयत्। पञ्चमी क्रियापदस्य विशेषणं समदृष्ट्या अपोषयत्। अत्र किं लेबन्तपदम् अस्ति? किम् अस्ति अत्र? दृष्टिः समदृष्टिः दृष्टिः गतिः मतिः यथा मतिः तृतीया विभक्ति तृतीया विभक्ति। समदृष्ट्या यथा दृष्टिः मतिः यत् मत्यां दृष्ट्या अपोषयत्। ओके नेक्स्ट। वैदिकमतं बौद्धमतं च तस्य काले अवर्धेताम्। किमस्ति क्रियापदं? मतं च तस्य काले अवर्धेताम् क्रियापदम्। रूपं किम्? धातु वचन लकार पद धातु वर्धधातु पदं किम् अस्ति? आत्मनेपदं द्विवचनं। वैदिकमतं बौद्धमतम् इति द्विवचनम्। अवर्थेतां लङ्लकार किं पुरुषः वचनं? प्रथमपुरुषः द्विवचनं। द्विवचनम्। अर्थः कः भवति? अवर्धेताम् अर्थः वर्धनम् अभवत्। ग्रोइंग वर्धनम् अभवत्। फॉर ग्रोइंग वर्धनम् अभवत्। कयोः? तयोः मतयोः। वैदिकमतं बौद्धमतं तयोः वर्धनम् अभवत् तस्य काले। ओके नेक्स्ट। श्रीहर्षः पंडितानां कवीनां च महान् श्रेयः अभवत्। महान् आश्रयः अभवत्। महान् श्रीहर्ष पंडितानां कवीनां च महान् आश्रयः अभवत्। आश्रयः what is आश्रयः? Shelter. Giving shelter. Patronize actually. मर्यादा मर्यादा न। महान् आश्रयः आश्रय सॉरी shelter. Shelter. Patronize maybe also. Patronize. What is it? Ashraya. Panditanam Kavinam cha. Ashraya could be patronize. patronize is Basically, the moola artha is like shelter gruham eva. आश्रय तेषां आश्रय निलयः पंडितानां कविना आश्रयः महान् आश्रयः। महान् इति विशेषणमस्ति आश्रयपदस्य पुल्लिङ्गपदमस्ति आश्रयः महान् इति पुल्लिङ्गपदम्। अत्र महत् इति प्रातिपदिकं महान् प्रथमा विभक्ति एकवचनं महान् पुल्लिङ्गे। ओके नेक्स्ट। तस्य आस्थान् कविषु बाणकविः प्रसिद्धः। आस्थानकविषु आस्थानम् आस्थानम् इत्युक्ते राजस्थानम्। आस्थानकविषु बाणकविः प्रसिद्धः। बाण इति कवि आसीत्। ओके नेक्स्ट वन।
बाणस्य कृतिषु कादम्बरी हर्षचरित इति काव्यद्वयं प्रसिद्धम्। बाणस्य कृतिषु कादम्बरी हर्षचरितं च इति काव्यद्वयं प्रसिद्धम्। बाणकविः इति प्रसिद्धकविः आसीत् बाणः, बाणभट्टः इति नाम। बाणस्य कृतिषु कादम्बरी हर्षचरितम् इति काव्यद्वयं प्रसिद्धम् अस्ति। कादम्बरी इति काव्यम् इति नास्ति, कादम्बरी इति तस्य गद्यकाव्यमस्ति। गद्यकाव्यमस्ति, पद्यम्। हर्षचरितमपि गद्यम्। कादम्बरी is a very complicated plot. It's a very famous, and Kadambari, if you read, he uses very long compound words. It's very interesting and it's a very complicated plot. Means story in a story in a story in a story, like that. Somebody tells story to somebody, then that he tells story to somebody, something happens. Interesting one. Okay, next one. हर्षचरिते बाणः श्रीहर्षस्य वृत्तम् अवर्णयत्। अवर्णयत् वर्णनाम अकरोत्। श्रीहर्षस्य वृत्तम्, श्रीहर्षस्य वृत्तम्, वृत्तम् लाइक चरितं, तस्य आचरणं, तस्य कथाम् अवर्णयत्। हर्षचरितम् इति सः रचनां कृत्वा तस्य रचनायां तस्य श्रीहर्षस्य कथां वर्णितवान् अस्ति सः। ओके, नेक्स्ट वन। श्रीहर्षः निपुणः कविः। श्रीहर्षः स्वयमेव अपि निपुणः कविः आसीत् इति नास्ति प्रथा। नागानन्दं रत्नावली प्रियदर्शिका चेति नाटकत्रयं स्वयं अरचयत्। तस्य कृतिषु नागानन्दं रत्नावली प्रियदर्शिका। श्रीवर्धनस्य शासनसमये संस्कृतभाषा सर्वतः समवर्धत। समवर्थ पुनः आत्मनेपदमस्ति। श्रीवर्ष तस्य शासनसमये राज्यकाले संस्कृतभाषा सर्वतः सर्वासु दिक्षु समवर्धत, सम्यक् वर्धनम् अभवत् तस्य। This is in which book? This is one called Sanskrita Prathama Bhaga, Ranganath Sharma. He was a very famous Vidwan Purvam. Yena likitamasti some asmin. It is available in our Bhai? I don't think so. I can make it available, or you can find it on archive.org. You can send the link. This is a good one. You can try reading it at least. There are most of the lessons are simple here. Only thing is that you should be able to like here Ashrayo Bhavat, and then some sandhis happening here. They are simple, not complicated, but if you understand them, they should be easy to read. कृपया लिंक प्रेषयतु महोदय। Okay. So just a couple minutes here. Bhaginyah etane khadishu. Just somebody else who want to read this? Mangala Bhagini. Just read these sentences here. Patatotra yatra artha jnayate artham jnatum idanim prayatnam. Mahoday, difficult for me to read. Please tell somebody. Samya Bhagini, on demand. महोदय। भगिन्यः एतानि फलानि खादिष्यन्ति। गावः So we are trying to finish this quickly in 4 minutes. So if any, these are the sentences using the Lit Lakara forms. So just we are reading the examples. If you do not understand any word, please ask quickly. Bhaginyah etani phalani khadishyanti. गावः अद्य चत्वरे
चरिष्यन्ति. Chatvarah. Chatvarah means like where like a four Chatvarah margaah milanti tatra. Where four like a Intersection, Mahoday. intersection, yeah. Or it also means Chatvarah also means like a front yard. Front yard also means Chatvarah. Okay. Ramah matulagrihe matulanim drakshyati. Now other thing is like charishanti. What is the meaning of charishanti? Grazing. So the charati has two meanings. One is bhramati atati, the other is grazing. Khadati iti charati api. Charati. So it has two meanings. Ramah matulagrahe matulanim drakshati. Okay. Agrimam. Amba adya mulakam vyanjanam pakshyati. Pakshati, hope you know, everybody remembers what is pakshati. Cooks. Pakshati, pachati, tasya lit lakaropam bhavishyat. Mulakam vanjanam. Vanjanam means muli. She is cooking muli. Muli, okay. Yuvam akashavani yantrat navinam vrittantam. It's vrittantam, right, Mahoday? Vrittantam shroshyatah. Vrittantam is vartam. Mam drishtva tava kukkurah palayishyate. तत्र पलायति पलायति इति आसीत् पलायते नॉट पलायति पलायते अत्र धातुः कः सो दिस वी हैव डिस्कस्ड बिफोर रिमेंबर मां दृष्ट्वा तव कुक्कुरः शुनकः पलायिष्यते पलायते अत्र पलायते इति लट्लकार पलायिष्यते लट्लकार धातुः कः गणः कः अत्र चुरादिगणः महोदय पलायनं धातुः दशमगणं चुरादिगणः धातुः कः पल so logically if it चुरादिगण like चोरयिष्यति पल इति धातु इति भाति तथा नास्ति इति so we discussed this before aya इति धातुः अयति but it पर इति उपसर्गयोजनेन पलायते इति भवति पर परा इति उपसर्गयोजनेन पराजयति यथा अस्ति तथा परा इति उपसर्गः तत्र पला अय परा अय अत्र परायति इति न भवति अत्र विशेषः अस्ति परा प्लस अय अस्मिन् सन्दर्भे in this combination only ra becomes la palayate and it becomes para atmanepadi palayate. So this is not this is like a simple prathama gana ayati I think. Okay, so it is not churadi gana. Oh, okay. Okay, next ayate or ayati bhadi gane. Next श्रान्तौ ऋषभौ शकटं न वक्ष्यतः. What is vakshatah? अर्थः कः? लट्लकाररूपं किम्? लट्लकाररूपं वहति वहति.
Oh, Shant. okay. So vahati, vahati means nayati, carry. Shanta vrishabho shakatam na vakshatah, bhavishyat kala rupam. Okay, next. एतं भारं बलवन्तः गर्दभाः वक्ष्यन्ति. तदेव वहति वक्षन्ति. अथ शीघ्रम् एव चन्द्रमाः उदेष्यति. अत्र उदेति इति लट्लकारम्. उदेति इत्युक्ते तस्य उदयः भवति. उदयः उत्तयः उदयः. चन्द्रमाः अथवा चन्द्रः. चन्द्रमस् इति शब्दः अत्र. चन्द्रमाः इति एकवचनं. चन्द्रमस् सकारान्त शब्दः चन्द्रमाः. अतः शीघ्रमेव चन्द्रः उदेष्यति. तस्य उदयः भवति. उत्तिष्ठति इत्युक्ते किम्? उपरि तिष्ठति इति उत्तिष्ठति. तथैव उत् अय उदेति. उत् एति. एति इति पदमस्ति. उत् एति. सः उपरि आगच्छति इति अर्थः. तस्य लृट् लकार उदेष्यति. सौचिकः सुन्दराणि लुग्नानि सेविष्यति. उदेत्यत्र इ इति धातु. इ. सौचिकः सुन्दराणि लुग्नानि सेविष्यति. लुग्नानि. What is lugna? लुग्नानि किम् अस्ति महोदय? लुग्नं सेविष्यति. सेविष्यति. So I'll have to look up later. Next. नर्तक्यः सायंकाले नर्तिष्यन्ति. अद्य गुरुः कठिनान् प्रश्नान् प्रक्ष्यति. तम् अन्नं विषयुक्तम् अन्नं मूषकाः मरिष्यन्ति. खादित्वा अन्नं खादित्वा मूषकाः मरिष्यन्ति. माता आगत्य मिष्टखादिकां वण्टयिष्यति. What is वण्टयिष्यति महोदय? वण्टयिष्यति. What is it? पचति एव. किं भगिनि? पचति. पचति न. So लक्ष्मीकान्त महोदय. मराठी मध्ये काय? वाटा. ते वाटा. हे वाटा काय? वाटा. वाटणे. वाटणे. वाटती. मिष्ट खादितं वाटण करती. अर्थं वदतु. अर्थं का? English. She is just near pressing or distribute. One taishati distribute. Okay. अहम् एतां मालां भगवते अर्पयिष्ये. गुरुः अद्य न पाठयिष्यति. गुरुः अद्य रामायणस्य कथां श्रावयिष्यति. कृषकाः वाट्यां बन्धगोभीन् रोपयिष्यन्ति. एषा पण्यशाला सायंकाले उद्घाटयिष्यते.
Ropayishanti, like eating. Ropayishanti. Shraveshanti means making them to hear. Now the other thing you forgot here. Now, this I was looking up. This one, see, you know here like Sauchika Sundarani Lugnani. I don't know what is Lugnani. I have to look. So some Vastrani. I think that is Vastrani. Sauchika Sundarani Vastrani Sevishyati atra asti. Sevishyati, what it should be like if you know Seva. Echana Janaha atra jananti Seva iti dhatuho तत्र पदं किं भवति लट्लकाररूपं किं भवति सेव सेवते सेवते इति पदं किं तत्र आत्मनेपदं वा परस्मैपदम् आत्मनेपदं सेवते इति आत्मनेपदम् अत्र सेविष्यति इति अस्ति परस्मैपदं तत्र सेव धातुः नास्ति अत्र तदिदानीम् अस्माभिः ऊहा करणीया किमिति ऊहा मीन्स् गेस् व्हाट् इस् सौचिकः किं करोति सौचिकः means the tailor kim karoti sevyati he stitches sevyati no sevyati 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 latlakare sevyati atra siv dhatu asti siv tasya bhavishyat kala rupam latlakaropam bhavati sevishyati. Okay. This is not serving, sevana. This is not sevanam. This is not sevate. This is siv dhatuh is stitching. Tasya vrit lakarupam sevishyati. What is Lugnani? I don't know. That is, I think it is Vastrani. Some Sundarani Vastrani. Okay, last four. Last two. Okay, this finished. Last one. Finished. Esha Panyashala Sayankale Udghatayishyate. What is Panyashala? Panyashala is apana. Apana means, you know, Market. market. It's actually Panyashala. Wherever the Kriyanam Vikriyanam bhavati, that's Panyashala. Apana. Actually, apana. Apana is also coming from Pana. In the apana. Pana means yatra Panyam bhavati. Kriyanam Vikriyanam bhavati, that's apana. So Panyashala, Sayankale Udghatayishyate. Okay, so we'll stop here today. Well, next week we'll start with Karmani Prayoga Rupani. Karmani Rupani, so far we are studying this Kartari Prayogaha Kasya Kriyapadanam, Kartari Prayoga. Now we'll start with Karmani Prayoga and in different lakaras. We'll finish it, that also, and then couple other topics remain after that, hopefully small ones, then we should be good. Okay? Dhanyavada, namaskara. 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 Suprabhat.